प्रचोदयात्। शुभ कामाय विद्महे कामधात्रे च धीमहि तन्नो धेनुः प्रचोदयात्। शुभ कामाय विद्महे कामधात्रे च धीमहि तन्नो धेनुः प्रचोदयात्। ॐ शुभकामाय विद्महे कामधात्रे च धीमहि तन्नो धेनुः प्रचोदयात्। शुभ कामाय विद्महे कामधात्रे च धीमहि तन्नो धेनुः प्रचोदयात्। शुभ कामाय विद्महे कामधात्रे च धीमहि तन्नो धेनुः प्रचोदयात्। शुभ कामाय विद्महे कामधात्रे च धीमहि तन्नो धेनुः प्रचोदयात्। शुभ कामाय विद्महे कामधात्रे च धीमहि तन्नो धेनुः प्रचोदयात्। ॐ शुभ कामाय विद्महे कामधात्रे च धीमहि तन्नो धेनुः प्रचोदयात्। ॐ शुभ कामाय विद्महे कामधात्रे च धीमहि तन्नो धेनुः प्रचोदयात्। शुभ कामाय विद्महे कामधात्रे च धीमहि तन्नो धेनुः प्रचोदयात्। ॐ शुभ कामाय विद्महे कामधात्रे च धीमहि तन्नो धेनुः प्रचोदयात्। ॐ शुभ कामाय विद्महे कामधात्रे च धीमहि तन्नो धेनुः प्रचोदयात्। शुभ कामाय विद्महे कामधात्रे च धीमहि तन्नो धेनुः प्रचोदयात्। ॐ शुभ कामाय विद्महे कामधात्रे च
धीमहि तन्नो धेनुः प्रचोदयात्। शुभकामाय विद्महे कामधात्रे च धीमहि तन्नो धेनुः प्रचोदयात्। शुभकामाय विद्महे कामधात्रे च धीमहि तन्नो धेनुः प्रचोदयात्। शुभकामाय विद्महे कामधात्रे च धीमहि तन्नो धेनुः प्रचोदयात्।